स्वागतम शुभ स्वागतम सर्वेभ्यः छात्रेभ्यः दशमी कक्षायाः शेमुषी पाठ्यपुस्तके सौहार्दं प्रकृतेः शोभा इति पाठं पठन्तः स्मः। एवं यदा वानराः वानराजपदाय अभिलषन्ति तं वानरं निराकरोति मयूरः। मयूरः वदति विधात्रा ब्रह्मणा जन्मसमये एव तस्मै शिखा दत्ता। सा शिखा राजमुकुटम् इव अस्ति तस्मात् जन्मना राजा अस्ति मयूरः। अतः सः वनस्यापि राजा भवितुम् इच्छति इति वदति। तस्य निन्दां करोति काकः यतः काकः पृच्छति मयूरः केवलं नर्तनं जानाति नर्तनात् किमपि अन्यत् न जानाति इति काकस्य अभिप्रायः। काकस्य वचनानि श्रुत्वा मयूरः तस्य प्रत्युत्तरं ददाति एवं मयूरः यतः मम नृत्यं तु प्रकृतेः आराधना पश्य पश्य मम पिच्छानाम् अपूर्वं सौन्दर्यं पिच्छान् उद्घाट्य नृत्यमुद्रायां स्थितः सन् न कोऽपि न कोऽपि त्रैलोक्ये मत्सदृशः सुन्दरः वन्यजन्तूनाम् उपरि आक्रमणं कर्तारं तु अहं स्वसौन्दर्येण नृत्येण च आकर्षितं कृत्वा वनात् बहिष्करिष्यामि। अतः अहमेव योग्यः वनराजपदाय। एतस्मिन्नेव काले व्याघ्रचित्रकौ अपि नदीजलं पातुम् आगतौ। एवं विवादं शृणुतः वदतः च व्याघ्रचित्रकौ अरे किं वनराजपदाय सुपात्रं चीयते एतदर्थम् आवामेव योग्यौ यस्य कस्यापि चयनं कुर्वन्तु सर्वसम्मत्या इति मयूरः वदति। द पिकाक् इस् टेलिङ्ग् यतः मम नृत्यं तु प्रकृतेः आराधना इट् इस् जस्ट् लैक् मै डान्स् इस् जस्ट् लैक् द सर्विङ्ग् टु द नेचर् इट् इस् द ब्यूटी इन् द नेचर् दट् मीन्स् इट् इस् just like respecting the nature. Pashya pashya, look, mama pichanam apurvam saundaryam. Look at the feathers. Look at my feathers. They are so beautiful. Pichan udghatya nrityamuddayam sthitasam. So it opens its feathers in a dancing force. Na kopi trailoke matsadrushaha sundaraha. In the entire universe, you cannot find anybody as smart as me. I am the most beautiful creature on the earth. Vanyajantunam upari akramanam kartaram. If anybody attacks on the wild animals, अहं स्वसौन्दर्येण नृत्येण च आकर्षितं कृत्वा वनात् बहिष्करिष्यामि। सो विथ् मै डान्स् ऐ विल् अट्राक्ट् हिम् एण्ड् ऐ विल् लीव् हिम् औट् आफ् दि फारेस्ट्। अतः अहमेव योग्यः वनराजपदाय। सो ऐ आम् द फिट् पर्सन् to become the king of the forest. Etasminneva kale vyagra chitrakau api nadi jalam patum agatau evam vivadam shrunutaha vadataha cha. At this time tiger and the cheetah come to drink water in the river. They listen to the conversation between these animals and they also come and say, Vyaghra Chitrakau, this
टाइगर एंड द चीता। अरे किम वनराजपदाय सुपात्रम चीयते, सो यू आर सेलेक्टिंग द राइट पर्सन टू द किंग ऑफ द फॉरेस्ट। एतदर्थं तु आवामेव योग्यो, सो फॉर दिस बिटवीन अस वी आर द फिट राइट पर्सन। यस्य कस्यापि चयनं कुर्वन्तु सर्वसम्मत्या। ऑल ऑफ यू हुम यू सेलेक्ट यू कैन सेलेक्ट, वी डोंट हैव एनी डिफरेंस बिटवीन अस, प्लीज यू सेलेक्ट ऑन योर ओन। इदानीं व्याकरणांशं पश्यामः। सो यतः मम नृत्यं तु प्रकृतेः आराधना, पश्य पश्य मम पिच्छानां अपूर्वं सौन्दर्यं। सौन्दर्यं विशेष्यम्, अपूर्वम् इति विशेषणम्। अपूर्वम् इत्यस्य समासः अस्ति न पूर्वम् अपूर्वम्। पिच्छानुद्घाट्य नृत्यं मुद्रायां स्थितः सन्, न कोऽपि कोऽपि कः अधिकम् अपि, कोऽपि पूर्वरूपसन्धिः। त्रैलोक्ये त्रयाणां लोकानां समाहारः त्रैलोक्यम्, त्रयाणां लोकानां समाहारः त्रैलोक्यं भवति। मत्सदृशः सुन्दरः, वन्यजन्तूनां वन्यानां जन्तूनाम् उपरि आक्रमणं कर्तारं तु अहं स्वसौन्दर्येण, स्वस्य सौन्दर्येण, स्वसौन्दर्येण, नृत्येण च आकर्षितं कृत्वा वनात् बहिष्करिष्यामि। ऐ विल् मेक् हिम् औट्। पश्यन्तु यदा बहिः इति शब्दः भवति तदानीं पञ्चमी विभक्ति, अतः अहमेव योग्यः वनराजपदाय, वनराजस्य पदाय, वनराजपदाय। व्याघ्रचित्रकौ, एतस्मिन् काले व्याघ्रचित्रकौ अपि नदीजलं पातुम् आगतौ। व्याघ्रचित्रकौ, राइट डाउन, वेरी वेरी इंपॉर्टेंट, दिस ऑफन कम्स इन द एग्जाम। व्याघ्रचित्रकौ, व्याघ्रः च चित्रकः च, द्वंद्वसमासः अस्ति, व्याघ्रः च चित्रकः च, व्याघ्रचित्रकौ। नदीजलम्, अत्र विग्रहः अस्ति, नद्याः जलं, नदीजलं, पातुं पादिकं तुम्, विवादं शृणुतः, शृणोति शृणुतः, शृण्वन्ति, वदति वदतः, वदन्ति। व्याघ्रचित्रकौ, व्याघ्रः च चित्रकः च, अरे किं वनराजपदाय सुपात्रं चीयते, एतदर्थं तु आवामेव योग्यौ। यस्य कस्यापि कस्यापि कस्य अधिकम् अपि, कस्यापि सवर्णदीर्घसन्धिः भवति। चयनं कुर्वन्तु सर्वसम्मत्या, सर्वसम्मत्या इति अर्थः। अनन्तरं पश्यामः, सिंहः, तूष्णीं भव भोः, युवामपि मत्सदृशौ भक्षकौ न तु रक्षकौ। एते वन्यजीवाः भक्षकं रक्षकपदयोग्यं न मन्यन्ते, अत एव विचारविमर्शः प्रचलति। बकः, सर्वथा सम्यगुक्तं सिंहमहोदयेन। वस्तुतः एव सिंहेन बहुकालपर्यन्तं शासनं कृतं, परमधुना तु कोऽपि पक्षी एव राजेति निश्चेतव्यम्। अत्र तु संशीतिलेशस्यापि अवकाशः एव नास्ति। सर्वे पक्षिणः उच्चैः आम् आम्, कश्चित् खगः एव वनराजः भविष्यति इति। परं कश्चिदपि खगः आत्मानं विना नान्यं कमपि अस्मै पदाय योग्यं चिन्तयति, तर्हि कथं निर्णयः भवेत्? तदा तैः सर्वैः गहननिद्रायां निश्चिन्तं स्वपन्तं उलूकं वीक्ष्य विचारितं यदेशः।
इति सिंहा तूष्णीं भवभोः द लायन कम्स व्हेन दिस टाइगर एंड द चीता आर फाइटिंग दैट वी आर द राइट पर्सन टू बिकम द किंग ऑफ द फॉरेस्ट देन लायन टेल्स युवामपि मत्सदृशौ भक्षकौ बोथ ऑफ यू लाइक मी यू आर द ईटर्स न तु रक्षकौ यू आर नॉट द प्रोटेक्टर्स एते वन्यजीवाः भक्षकं रक्षकपदयोग्यं न मन्यन्ते दीस् एनिमल्स् आर् नाट् एक्सेप्टिङ्ग् द ईटर्स् आस् देर् लीडर्स् अत एव विचारविमर्शः प्रचलति दट्स् वै दिस् डिस्कशन् ईस् टेकिङ्ग् प्लेस् बकः सर्वथा सम्यक् उक्तं सिंहमहोदयेन यस् टुडे लयन् ईस् स्पीकिङ्ग् करेक्ट्लि वस्तुतः एव सिंहेन बहुकालपर्यन्तं शासनं कृतं सो दिस् लयन् रूल्ड् अस् फार् मेनी इयर्स् परम् अधुना तु कोऽपि पक्षी एव राजेति निश्चेतव्यं बट् टुडे वी हाव् टु डिसैड् दट् वन् आफ् दि बर्ड्स् शुड् बि द किङ्ग् आफ् दिस् फारेस्ट् अत्र तु संशीतिलेशस्यापि अवकाशः एव नास्ति इन् दिस् देर् इस् नो डौट् अट् आल् बिकास् लयन् रूल्ड् फार् मेनी इयर्स् एण्ड् दिस् टैम् वी हाव् टु चूस् ए बर्ड् एस् अवर् किङ्ग् सर्वे पक्षिणः उच्चैः आल् द बर्ड्स् लौड्लि आम् आम् कश्चित् खगः एव वनराजः भविष्यति इति All birds are happy that yes, one bird will become the king of the forest. Param kaschidapi khagaha atmanam vina nanyam kamapi asmi padaya yogyam chintayati. So bad thing is that all the birds other than himself then don't think other birds are fit for the king of the forest. Tarhi कथं निर्णयः भवेत् हौ केन् यू डिसैड् देन् तदा तैः सर्वैः गहननिद्रायां निश्चिन्तं स्वपन्तम् उलूकं वीक्ष्य विचारितं देन् आल् आफ् दे लुक् अट् द वाट् उलूकः उलूकः औल् दे लुक् अट् द औल् वेन् आल् आर् शौटिङ्ग् ही इस् happily sleeping the uluka was sleeping very happily then they decide what do they decide how do they decide we will see in the next period bhavatu shubhadinam bhavatu anudinam dhanyavadah grihe eva tishtantu swasthah bhavantu